भगवते महालक्ष्मी माता की मोचने सुगंधनाश्रित पादयुते जय जय हे मधुसूदनि कामिनि धैर्य लक्ष्मी सदपालयमान् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये लतगज तुंगर रागपदादद साममृतान् परिजनमण्डित लोकमितान् हरिहर ब्रह्म सुपूजित सेवित ताप निवारिणि पादयुते जय जय हे मधुसूदनि राज्य विष्णु भक्ते च धीमहि तन्नो लक्ष्मी प्रचोदयात् लक्ष्मी महामाये नारायणे नमोस्तुते ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि प्रचोदयात् हरम् ओम भद्रहरे देवे महालक्ष्मी नमोस्तुते अहिकारिं कलमनाशिनी कामिनी वैदिकरूपिणि वेदमये क्षीरसमुद्भव मंगलरूपिणि मंत्रनिवासिनि मंत्रनुते मंगलदायिनि अम्बुजवासिनि देवगणाश्रित पादयुते जय जय हे मधुसूदन कामिनि धान्य लक्ष्मी सदपालयमान् जय वर रावर ओम सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् सधूने विश्वतोरुद्राः अद्वदिष्टदशाङ्गुलम् पुरुषयेवेदं सर्वम् यद्भूतं यस्य भूयाम् उताम्रतत्त्वशेषाणः यदन्नेनातिरोहति एतावानस्य निधिनः अतो जायानं चतुर्षः पादश्ययन् विश्वभूतानि विपादश्यामितुन्द्रीन् दीपाद्धूतहृदयत्पुरुषः पादश्ययन् भवत्पुनः ततो विश्वं वक्रामदान् शासनाय शरे अधीन् तस्मादिगड्डडवृतान् विभागो अविपुरुषः सधातो अत्तरिष्यतम् पश्चाद्भ्रमेणतो पुनः यत्पुरुषेण हविषान् वीरायज्ञरतन्वतान् वसन्तो शाशिराज्यम् ग्रीष्मं विध्वं शरद्भवे सत्ताशासनपरिवयः सप्तसमिवक्रपाः देवाय दग्धतन्मानः अदग्नपुरुषं दशो अन्यद्वेन बहिर्षि प्रोक्षेण पुरुषं जातमग्रदा देवाय अरुण्यच्चे तस्मादज्ञा सर्वभूतः सामानि जज्ञरे चन्दानुजन्मे तस्मादजायत अजायन्त एके च तस्मात् जाता अजावयः यत्पुरुषेण हविषा